श्रीगायत्र्यक्षरवल्लीस्तोत्रम्। तत्कारं चम्पकं पीतं ब्रह्मविष्णुशिवात्मकं शान्तं पद्मासनारूढं ध्यायेत् स्वस्थानसंस्थितं। सकारं चिन्तयेच्छान्तम् अतसी पुष्पसन्निभं पद्ममध्यस्थितं काम्यमुपपातकनाशनं। विकारं कपिलं चिन्त्यं कमलासनसंस्थितं ध्यायेच्छान्तं द्विजश्रेष्ठो महापातकनाशनं। तुकारं चिन्तयोत्राज्ञा इन्द्रनीलसमप्रभं निर्दहेत् सर्वदुःखस्तु ग्रहरोगसमुद्भवं। वकारं वह्निदीप्ताभं चिन्तयित्वा विचक्षणः भ्रूणहत्याकृतं पापं तत्क्षणादेव नाशयेत्। रेकारं विमलं ध्यायेच्छुद्धस्फटिकसन्निभं पापं नश्यति तत् क्षिप्रमगम्यागमनोद्भवं। निकारं चिन्तयोद्योगी विद्युद्वल्लीसमप्रभम् अभक्ष्यभक्षजं पापं तत्क्षणाद्देव नश्यति। यङ्कारं तारकावर्णमिन्दुशेखरभूषितं योगिनां वरदं ध्यायेद्ब्रह्महत्याघनाशनं। भकारं कृष्णवर्णं तु नीलमेघसमप्रभं ध्यात्वा पुरुषहत्यादि पापं नाशयति द्विजः। गोकारं रक्तवर्णं तु कमलासनसंस्थितं तं गोहत्याकृतं पापं नाशयेच्छ विचिन्तयन्। देकारं मकरश्यामं कमलासनसंस्थितं चिन्तयेत् सततं योगी स्त्रीहत्यादहनं परम्। वकारं शुक्लवर्णं तु जाजीपुष्पसमप्रभं गुरुहत्याकृतं पापं ध्यात्वा दहति तत्क्षणात्। स्यकारं च तदा पीतं सुवर्णसदृशप्रभं मनसा चिन्तितं पापं ध्यात्वा दहति निश्चयम्। धीकारं चिन्तयोच्छुभ्रं कुन्दपुष्पसमप्रभं पितृमातृवदात् पापान्मुच्यते नात्र संशयः। मकारं पद्मरागाभां चिन्तयोद्दीप्ततेजसं पूर्वजन्मार्जितं पापं तत्क्षणाद्देव नश्यति। हिकारं शङ्खवर्णं च पूर्णचन्द्रसमप्रभम् अशेषपापदहनं ध्यायेन्नित्यं विचक्षणः। धिकारं पाण्डुरं ध्यायेत् पद्मस्योपरि संस्थितं प्रतिग्रहकृतं पापं तत्क्षणाद्देव नश्यति। एकारं रक्तवर्णं तु इन्द्रगोपसमप्रभं ध्यात्वा प्राणिवधं पापं दहत्यग्निरिवेन्धनं। द्वितीयच्छैव यः प्राप्तो एकारो रक्तसन्निभः निर्दहेत् सर्वपापानि नान्यै पापैश्च लिप्यते। नकारन्तु मुखं पूर्वमादित्योदयसन्निभं सकृद्ध्यात्वा द्विजश्रेष्ठ सगच्छेदैश्वर्यं परम्। नीलोत्पलदलश्यामं प्रकारं दक्षिणाननं सकृद्ध्यात्वा द्विजश्रेष्ठ सगच्छेद्वैष्णवं पदम्। श्वेतवर्णं तु तत्पीतं चोकारं पश्चिमाननं सकृद्ध्यात्वा द्विजश्रेष्ठ रुद्रेण सह मोदते। शुक्लवर्णेन्दुसङ्काशं दकारं चोत्तराननं सकृद्ध्यात्वा द्विजश्रेष्ठ सगच्छेद्ब्रह्मणः पदम्। यात्कारस्तु शिरः प्रोक्तश्चतुर्थवदनप्रभः प्रत्यक्षफलदो ब्रह्मा विष्णुरुद्रात्मकः स्मृतः। एवं ध्यात्वा तु मेधावी जपं होमं करोति यः न भवेत् पातकं तस्य अमृतं किं न विद्यते। साक्षाद्भवत्यसौ ब्रह्मा स्वयंभू परमेश्वरः। इति श्री गायत्र्यक्षरवल्लीस्तोत्रम्।